दयो संस्मरणात् पुंसां सर्वतो जयमंगलम्। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। तदेव लग्नं सुदिनं तदेव ताराबलं चंद्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपतेदेन्द्रियों स्मरामि। यत्र योगेश्वरः कृष्णो इसरपार्थो धनुर्धरः तत्र श्रीर्विजयो भूति ध्रुवानि तिर्मतिर्मम स्मृते सकल कल्याणभाजनं यत्र जायते पुरुषस्तमजं नित्यं प्रजामि शरणं हरिं सर्वदा सर्वकार्येषु नास्ति तेषां मङ्गलम्। अयं मुहूर्त सुमुहूर्तोऽस्तु। अयं मुहूर्त सुमुहूर्तोऽस्तु। एता सुमुहूर्तकाले सूर्यादीनां नवानां ये ग्रहाणाम् अत्यन्त अनुकूलताफलसिद्धिरस्तु। सावधान सुमुहूर्ते सावधान।